श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 19तमः सर्गः। ततः शरं दाशरथिः सन्धायामित्रकर्षणः ससर्ज राक्षसेन्द्राय क्रुद्धः सर्प इव स्वसन्। तस्य जातलनिर्घोषम् सश्रुत्वा रावणात्मजः विवर्णवदनो भूत्वा लक्ष्मणं समुदैक्षत। तं विवर्णमुखं दृष्ट्वा राक्षसं रावणात्मजं सौमित्रिं युद्धसंयुक्तं प्रत्युवाच विभीषणः। निमित्तान्यनुपश्यामि यान्यस्मिन् रावणात्मजे त्वरतेन महाबाहो भग्नयेष न संशयः। ततः सन्धाय सौमित्रिः बाणान् अग्निशिखोपमान् मुमोच निशितांस्तस्मिन् सर्पानिव महाविशान्। शक्राशनिसमस्पर्शैः लक्ष्मणेनाहतः शरैः मुहूर्तम् अभवन्मूढः सर्वसंक्षुभितेन्द्रियः। उपलभ्य मुहूर्तेन संज्ञां प्रत्यागतेन्द्रियः ददर्शावस्थितं वीरं वीरो दशरथात्मजम्। सोऽभिचक्राम सौमित्रिं रोषात् संरक्तलोचनः अब्रवीच्चैनमासाद्य पुनः सपरुषं वचः। किं न स्मरसि तद्युद्धे प्रथमे मत्पराक्रमं निबद्धस्त्वं सह भ्रात्रा यदा भुवि विवेष्टसे। युवां खलु महायुद्धे शक्रासनिसमैः शरैः शायितौ प्रथमं भूमौ विसङ्नौ सपुरःसरौ। स्मृतिर्वा नास्ति ते मन्ये व्यक्तं वा यमसादनं गन्तुमिच्छसि यस्मात् त्वं मां दर्शयितुमिच्छसि। यदि ते प्रथमे युद्धे न दृष्टो मत्पराक्रमः अद्य ते दर्शयिष्यामि तिष्ठेदानीं व्यवस्थितः। इत्युक्त्वा सप्तभिर्बाणैः अभिविव्याध लक्ष्मणं दशभिस्तु हनूमन्तं तीक्ष्णधारैः शरोत्तमैः। ततः शरशतेनैव सुप्रयुक्तेन वीर्यवान् क्रोधात् द्विगुणसंरब्धः निर्बिभेद विभीषणम्। तद्दृष्ट्वेन्द्रजिताकर्म कृतं रामानुजस्तदा अचिन्तयित्वा प्रहसन् नैतत्किञ्चिदिति ब्रुवन्। मुमोच सशरान् घोरान् सङ्गृह्य नरपुङ्गवः अभीतवदनः क्रुद्धः रावणिं लक्ष्मणो युधि। नैवं रणगताः शूराः प्रहरन्ते निशाचरा लघवश्चाल्पवीर्याश्च सुखाहि मे शरास्तव। नैवं शूरास्तु युध्यन्ते समरे जयकाङ्क्षिणः इत्येवं तं ब्रुवाणस्तु शरवर्षैरवाकिरत्। तस्य बाणैः सुविध्वस्तं कवचं हेमभूषितं व्यसीर्यतरथोपस्थे ताराजालमिवाम्बरात्।
विधूतवर्मा नाराचैः बभूव सकृतौ रणः इन्द्रजित् समरे वीरः प्ररूढ इव सानुमान् ततः शरसहस्रेण संक्रुद्धो रावणात्मजः बिभेद समरे वीरं लक्ष्मणं भीमविक्रमः व्यसीर्यत महादिव्यं कवचं लक्ष्मणस्य च कृतप्रतिकृतान्योन्यं बभूवतुरभिद्रुतौ अभीक्ष्णं निःश्वसन्तौ तौ युध्येतां तुमुलं युधि शरसंकृतसर्वाङ्गौ सर्वतो रुधिरोक्षितौ सुदीर्घकालं तौ वीरौ अन्योन्यं निशितैः शरैः ततक्षतुर्महात्मानौ रणकर्मविशारदौ बभूवतुश्चात्मजये यत्तौ भीमपराक्रमौ तौ शरौघैस्तदाकीर्णौ निकृत्तकवचध्वजौ स्रवन्तौ रुधिरं चोष्णं जलं प्रस्रवणाविव शरवर्षं ततो घोरं मुञ्चतोर्भीमनिस्वनम् सासारयोरिवाकाशे नीलयोः कालमेघयोः तयोरथ महान् कालः व्यत्ययाद्युध्यमानयोः न च तौ युद्धवैमुख्यं श्रमं वाप्युपजग्मतुः अस्त्राण्यस्त्रविदां श्रेष्ठौ दर्शयन्तौ पुनः पुनः शरान् उच्चावचाकारान् अन्तरिक्षे बबन्धतुः व्यपेतदोषम् अस्यन्तौ लघुचित्रं च सुष्ठु च उभौ तौ तुमुलं घोरं चक्रतुर्नरराक्षसौ तयोः पृथक् पृथक् भीमः शुश्रुवेतलनिस्वनः प्रकम्पयन् जनं घोरः निर्घात इव दारुणः स तयोर्भ्राजते शब्दः तदा समरसक्तयोः सुघोरयोर्निष्टनतोः गगने मेघयोर्यथा सुवर्णपुङ्खैर्नाराचैः बलवन्तौ कृतौ व्रणौ प्रशुश्रुवाते रुधिरं कीर्तिमन्तौ जये धृतौ ते गात्रयोर्निपतिताः रुक्मपुङ्खाः शरायुधि अश्रुङ्नद्धा विनिष्पत्या विविशुद्धरणीतलम् अन्ये सुनिशितैः शस्त्रैः आकाशे सञ्जघट्टिरे बभञ्जुश्चिच्छिदुश्चान्ये तयोर्बाणाः सहस्रशः स बभूवरणो घोरः तयोर्बाणमयश्च यः अग्निभ्यामिव दीप्ताभ्यां सत्रे कुशमयश्च यः तयोः कृतौ व्रणौ देहौ शुशुभाते महात्मनोः सपुष्पाविव निष्पत्रौ वने शाल्मलिकिं शुकौ चक्रतुस्तुमुलं घोरं सन्निपातं मुहुर्मुहुः इन्द्रजिल्लक्ष्मणश्चैव परस्परवधैषिणौ लक्ष्मणो रावणिं युद्धे
रावणिश्चापि लक्ष्मणम् अन्योन्यं तावभिघ्नन्तौ न श्रमं प्रत्यपद्यताम् बाणजालैः शरीरस्थैः अवगाढैस्तरस्विनौ शुशुभाते महावीर्यौ प्ररूढाविव पर्वतौ तयोरुधिरसिक्तानि संवृतानि शरैर्भृशम् बभ्राजुः सर्वगात्राणि ज्वलन्त इव पावकाः तयोरथ कालः व्यत्ययाद्युध्यमानयोः न च तौ युद्धवैमुख्यं श्रमं वाप्युपजग्मतुः अथ समरपरिश्रमं निहन्तुं समरमुखेष्वजितस्य लक्ष्मणस्य प्रियहितमुपपादयन्महौजाः समरमुपेत्य विभीषणोऽवतस्थे इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 89तमः सर्गः।